वर्णवास्तुभ्यो नमः मे वर्णश्रुतिहवमध्याचमर्यात्वामवस्यराचके वरुणदेवताभ्यो नमः ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि नवरतहितस्वर्णसिंहासनार्थे अक्षतानि समर्पयामि पादयोः पाद्यम् अस्यार्घ्यं मुखे शुद्धाचमनीयं समर्पयामि शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्धाचमनीयं समर्पयामि वस्त्रार्धे पुष्पं समर्पयामि इటు అటుపోతుంది దారేడున్నట్టు अर्धे पुष्पं समर्पयामि वरुणदेवताभ्यो नमः श्रीगन्धान् धारयामि ओम यमं मे वर्णश्रुतिहवमध्याचमृडयात्वामवस्यराजके तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशा आस्तेजमानो हविर्भिः अहेडमानो वर्णेह बोधिर्षगुं समान आदिः प्रमोषीः स्वस्ति पुण्याः वाचन समृद्धिरस्तु वरदसम्पूर्णमस्तु नंदीश्वर गोत्राभिवृद्धिरस्तु शांतिः पुष्टिस्तुष्टिश्चास्तु शुभगुं शुभमस्तु प्रणविगो ब्राह्मणेभ्यो शुभं भवतु इष्टसम्पदस्तु सर्वसम्पदस्तु शुद्ध्यर्थमार्जनं करिष्ये कलशस्तपल्लवान् गृहीत्वा वक्षमाणमन्त्रैः मार्जयेतु ओम भूर्भुवस्वाहत्सावितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यः प्रचोदयात् आपो हिष्ठामयो भवस्तान ऊर्जेदधातनामहेरणा अजिचक्षासेयो शिवतामोरसस्तस्या भाजे देहनः उशतीरेव मातरः तस्मारङ्गमामवो यस्य क्षया अजिजिन्वादापो जनयाथाचनः चिक्पतिर्मापनातु वाक्पतिर्मापनातु देवो मा आसपितापो नात्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः చెంబులు కాదు బిందెలతో చెంబులతో చెంబులే ఊట ఊడుతుంది లోపల కన్నా బంగారం చెంబులు వెండి చెంబులు నీళ్ళు చల్లుతూ వెళ్తాను వెనకాల రెండు చెప్పుని చల్లుకుంటారు ओमापोहिष्ठामयो भवस्तान ऊर्जेतदातनामहेरणा अजिचक्षासेयो शिवतामोरसस्तस्या भाजे देहनः उशतीरेव मातरः तस्मारङ्गमामवो यस्य क्षया अजिजिन्वाथः आपो जनयाथाचनः ఆకుతోదల్లక్క चिक्पतिर्मापनाद वाक्पतिर्मापनाद देवो मा आसवितापो नात्वच्छिद्रेण पवित्रेण अस्यादे पवित्रपदे पवित्राभूतस्यङ्गा वजस्पतिभ्यां वजोषादे दिव्यन्तरिक्षे वजोधाः